अयोध्याकाण्ड अष्टमः सर्गः मन्थरोपजापः। मन्थरा त्वभ्यसूयेनामृतस्य जाभरणं च तत् उवाचेदं ततो वाक्यं कोपदुःखसमन्विता। हर्षं किमदमस्थाने कृतवत्यसि बालिशे शोकसागरमध्यस्थाम् आत्मानं नावबुध्यसे। मनसा प्रहसामि त्वां देवी दुःखार्दिता सती यच्छोचिताव्यये हृष्टासि प्राप्येदं व्यसनं महत्। शोचामि दुर्मति त्वं ते काहि प्राज्ञा प्रहर्षयेत्। अरे सपत्नी पुत्रस्य वृद्धिं मृत्योरिवागतां भरतादेव रामस्य राज्यसाधारणात् भयं तद्विचिन्त्या विषण्णास्मि भयं भीताद्विजायते। लक्ष्मणो हि महेश्वासो रामं सर्वात्मना गतः शत्रुघ्नश्चापि भरतं काकुत्स्थं लक्ष्मणो यथा प्रत्यासन्नाक्रमेणापि भरतस्यैव भामिनी। राज्यक्रमो विप्रकृष्टस्तयोस्तावद्यमीयसोः विदुषश्च क्षत्रचारित्रे प्राज्ञस्य प्राप्तकारिणः भयात् प्रवेपे रामस्य चिन्तयन्ति तवात्मजं। सुभगा खलु कौसल्या यस्या पुत्रोऽभिषेक्ष्यते यौवराज्येन महता श्वः पुष्येण द्विजोत्तमैः। प्राप्तां वसुमतीं प्रीतिं प्रतीतां तां हतद्विषम् उपस्तस्यापि कौसल्यां दासीवा त्वं कृताञ्जलिः। एवं च त्वं सास्माभिस्तस्या प्रेष्या भविष्यसि पुत्रश्च तव रामस्य प्रेष्यभावं गमिष्यति। हृष्टा खलु भविष्यन्ति रामस्य परमा स्त्रियः अप्रहृष्टा भविष्यन्ति स्नुषास्ते भरतक्षये। तां दृष्ट्वा परमप्रीता भ्रुवन्ति मन्तरां ततः। रामस्यैव गुणान् देवी कैकेयी प्रशंसः धर्मज्ञो गुरुभिर्दन्तः कृतज्ञः सत्यवाक् शुचिः। रामो राज्ञः सुतो ज्येष्ठो यौवराज्यमतोऽर्हति। भ्रातॄन् भृत्यांश दीर्घायुः पितृवत् अल्पायुष्यति। सन्तप्यसे कथं कुब्जे श्रुत्वा रामाभिषेचनं भरतश्चापि रामस्य ध्रुवं वर्षशतात् परम्। पितृपैतामहं राज्यं प्राप्नुयात् पुरुषशबः सा त्वमभ्युदये प्राप्ते दह्यमानेव मन्थरे भविष्यति च कल्याणे किमर्थं परितप्यसे। यथा मे भरतो मान्यस्तथा भूयोऽपि राघवः कौसल्यातोऽतिरिक्तं च स तु शुश्रूषते हि माम्। राज्यं च यदि रामस्य भरतस्यापि तत्तदा मन्यते हि यथात्मानं तथा भ्रातृंश्च राघवः। कैकेय्या वचनं श्रुत्वा मन्थरा भृश्य दुःखिता दीर्घमुष्णं विनिश्चस्य कैकेयीमिदमब्रवीत्। अनर्थदर्शिनी मौढ्यामान्नात्मानमवध्यसे शोकव्यसनविस्तीर्णे मज्जन्ति दुःखसागरे। भविता राघवो राजा रामस्य च यः सुतः राजवंशास्तु भरतः कैकेयी परिहास्यते। न हि राज्ञः सुताः सर्वे राज्ये तिष्ठन्ति भामिनि स्थाप्यमानेषु सर्वेषु सुमहाननयो भवेत्। तस्माज्ज्येष्ठे हि कैकेयी राज्यतन्त्राणि पार्थिवाः स्थापयन्त्यनवद्याङ्गी गुणवत्वतिरेषु च। असावत्यन्तनिर्भग्नास्तव पुत्रो भविष्यति अनाथवत् सुखेभ्यश्च राजवंशाश्च हास्यते। साहं त्वदर्थे सम्प्राप्ता त्वं तु मां नावबुध्यसे। सपत्नीवृद्धौ यामे त्वं प्रदेयं दातुमिच्छसि। ध्रुवं तु भरतं रामः प्राप्य राज्यमकण्टकं देशान्तरं नाययिता लोकान्तरमथापि वा। बाल एव हि मातुल्यं भरतो नायितस्त्वया सन्निकर्षाच्च सौहार्दं जायते स्थावरेष्वपि। भरतस्याप्यनुवशः शत्रुघ्नोऽपि समं गतः लक्ष्मणो हि यथा रामं तथासौ भरतं गतः। श्रूयते च द्रुमः कश्चिच्छेत्तव्यो वनजीविभिः सन्निकर्षादिभिः
शीकाभिर्मोचितः परमाद्भयात् गोप्ता हि रामं सौमित्री लक्ष्मणं चापि राघवः अश्विनोरिव सौभ्रात्रं तयोर्लोकेषु विश्रुतं तस्मान्ना लक्ष्मणे रामः पापं किञ्चित् करिष्यति रामस्तु भरते पापं कुर्यादिति न संशयः तस्माद्राजगृहाद् देवी वनं गच्छतु ते सुतः एतद्धि रोचते मह्यं भृशं चापि हितं तव एवं ते ज्ञाति पक्षस्य श्रेयश्चैव भविष्यति यदि चेद्भरतो धर्मात् पित्र्यं राज्यमवाप्स्यति स ते सुखोचितो बालो रामस्य सहजो रिपुः समृद्धार्थस्य नष्टार्थो जीविष्यति कथं वशे अभिद्रुतमिवारण्ये सिंहेन गजयूथपं प्रच्छाद्यमानं रामेण भरतं त्रातुमर्हसि दर्पान् निराकृता पूर्वं तया सौभाग्यवत्तया राममाता सपत्नी ते कथं वैरं न यातयेत् यदा हि रामः पृथिवीमवाप्स्यति प्रभोतरत्नाकरशैलपत्तनां तदा गमिष्यस्य शुभं पराभवं सहैव दीना भरतेन भामिनी यदा हि रामः पृथिवीमिवाप्स्यसि ध्रुवं प्रनष्टो भरतो भविष्यति अतो हि सञ्चिन्तय राज्यमात्मजे परस्य चैवाद्य विवासकारणम् तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे मन्थरोपजापो नाम 8मः सर्गः अथ 9मः सर्गः रामप्रवासनोपायचिन्ता एवमुक्ता तु कैकेयी क्रोधेन ज्वलितानना दीर्घमुष्णं विनिश्वस्य मन्थरामिदमब्रवीत् अद्य राममितः क्षिप्रं वनं प्रस्थापयाम्यहं यौवराज्येन भरतं क्षिप्रमेवाभिषेचये इदं त्विदानीं सम्पश्य केनोपायेन मन्थरे भरतः प्राप्नुयात् राज्यं न तु रामः कथञ्चन एवमुक्ता तदा देव्या मन्थरा पापदर्शिनी रामार्थामुपहिंसन्ति कैकेयीमिदमब्रवीत् हन्तेदानीं प्रवक्ष्यामि कैकेयी श्रूयतां च मे यथा ते भरतो राज्यं पुत्रः प्राप्स्यति केवलं किं न स्मरसि कैकेयी स्मरन्ती वा निगूहसे यदोच्यमानामात्मार्थं मत्तस्त्वं श्रोतुमिच्छसि मयोच्यमानं यदि ते श्रोतुं छन्दो विलासिनी श्रूयतामभिधास्यामि श्रुत्वा चापि विमृश्यतां श्रुत्वैवं वचनं तस्या मन्थरायास्तु कैकेयी किञ्चिदुत्थाय शयनात् स्वात्तीर्णादिदमब्रवीत् कथय त्वं ममोपायं केनोपायेन मन्थरे भरतः प्राप्नुयाद्राज्यं तं तो नाम रामः कथञ्चन एवमुक्ता तु कैकेय्या मन्थरा पापदर्शिनी रामार्थामुपहंसन्ति कुब्जा वचनमब्रवीत् पुरा दैवासुरे युद्धे सह राजर्षिभिस्पतिः अगच्छत्वामुपादाय देवराजस्य साह्यकृत् दिशमास्ताय वै देवी दक्षिणां दण्डकान् प्रति वैजयन्तमिति ख्यातं पुरं तत्र तिमध्वजः स शम्बर इति ख्यातः शतमालो महासुरः ददौ शक्रस्य सङ्ग्रामं देवसङ्घैर्निर्जितः तस्मिन् महति सङ्ग्रामे पुरुषान् क्षतविक्षतान् रात्रौ प्रसुप्तान् घ्नन्ति स्म तरसा साध्य राक्षसाः तत्राकरोन्महायुद्धं राजा दशरथस्तदा असुरैश्च महाबाहुः शत्रैश्च शकलीकृतः अपवाह्या त्वया देवी सङ्ग्रामान्नष्टचेतनः तत्रापि वीक्षतश्शत्रैः प्रतिस्थे रक्षितत्वया तुष्टेन तेन दत्तौ ते द्वौ शुभदर्शने सत्त्वयोक्तः पतिर्देवी यदेच्छयन् तदा वरौ गृह्णीयामिति तत्तेन तथेत्युक्तं महात्मना अनभिज्ञाह्ययं देवी त्वयैव कथिता पुरा कथैषा तव तु स्नेहान् मनसा धार्यते माया रामाभिषेकसंभारान् निगृह्य विनिवर्तय तौ च याचस्व भर्तारं भरतस्य
अभिषेचनं प्रव्राजनं च रामस्य त्वं वर्षाणि चतुर्दश हि वर्षाणि रामे प्रव्राजिते वनं प्रजाभावगतस्नेहः स्थिरा पुत्रो भविष्यति क्रोधागारं प्रविश्याद्य क्रुद्धे वाश्वपतेः सुते शेषानन्तर्हितायां त्वं भूमौ मलिनवासिनि मास्मैनं प्रत्युदीक्षेथा मा चैनामभिभाषदाः रुदन्ती पार्थिवं दृष्ट्वा जगत्यां शोकलालसा दयिता त्वं सदा भर्तुरत्र मे नास्ति संशयः त्वत्कृते सा महाराजो विषेदपि हुताशनं न त्वां क्रोधयितुं शक्तो न क्रुद्धां प्रत्युदीक्षितुं तव प्रियार्थं राजा हि प्राणानपि परित्यजेत् न ह्यतिक्रमितुं शक्तस्तव वाक्यं महीपतिः मन्दस्वभावे बुद्ध्यस्व सौभाग्याबलमात्मनः मणिमुक्ता सुवर्णानि रत्नानि विविधानि च दद्याद्दशरथो राजा मास्मातेषु मनः कृथा यौ तौ दैवासुरे युद्धे वरौ दशरथो ददौ तौ स्मारयामः भागे सोऽर्थो मा त्वामतिक्रमेत् यदा तु ते वरं दद्यात् स्वयमुत्ताप्य राघवः व्यवस्थाप्य महाराजं त्वमिमं वृणुया वरं रामं प्रव्राजयारण्ये 9 वर्षाणि 5 च भरतः क्रियतां राजा पृथिव्या पार्थिवर्षभः 14 हि वर्षाणि रामे प्रव्राजिते वनं रूढश्चाकृतमूलश्च शेषं स्थास्यति ते सुतः रामप्रव्राजनं चैव देवीया च सतं वरम् एवं सिद्ध्यन्ति पुत्रस्य सर्वार्थास्तव भामिनि एवं प्रव्राजितश्चैव रामो भविष्यति भरतश्च हतामित्रस्तव राजा भविष्यति येन कालेन रामश्च वनात् प्रत्यागमिष्यति तेन कालेन पुत्रस्ते कृतमूलो भविष्यति सङ्गृहीतामनुष्टश्च सुहृद्भिः सार्धमात्मवान् प्राप्तकालं तु ते मन्ये राजानं मीतसध्वस रामाभिषेकसंभारान् निगृह्य विनिवर्तय अनर्थरूपेण ग्राहिता सा ततस्थया हृष्टा प्रतीता कैकेयी मन्थरामिदमब्रवीत् सा हि वाक्येन कुब्जायाः किशोरीवोत्पथं गता कैकेयी विस्मयं प्राप्ता परमदर्शना कुब्जे त्वां नावजानामि श्रेष्ठाभिधायिनीं पृथिव्यामसि कुब्जानामुत्तमा बुद्धिनिश्चये त्वमेव तु ममार्थेषु नित्ययुक्ता हितैषिणी नाहं समवबुध्येयं कुब्जे राज्ञश्चिकीर्षितं सन्ति दुःखं संस्थिता कुब्जा वक्रा परमदारुणाः त्वं पद्ममिव वातेन सन्नता प्रियदर्शन पुरस्तेभिः निविष्टं वै यावत् स्कन्धं समुन्नतम् अधस्ताच्चोदरं शातं सुनाभामिव लज्जितं परिपूर्णं तु जघनं सौपीनौ च पयोधरौ विमलेन्दु समं वक्त्रं महो राजसि मन्थरे जघनं तव निर्मृष्टं रशनादामशोभितम् जङ्घे वृषमुपन्यस्ते पादौ चाप्यायतावुभौ त्वमायताभ्यां शक्तिभ्यां मन्थरे क्षोमवासिनीम् अग्रतो मम गच्छन्ति राजहंसीव राजसे आसन्याः शम्बरे मायाः सहस्रामसुधाराधिपे सर्वास्त्वयि निविष्टास्ता भूयाश्चान्याः सहस्रशः तवेदं स्थगो यद्दीर्घं रथा घोणामिवायतं मतयः क्षात्रविद्याश्च मायाश्चात्रावसन्ति ते अत्र ते प्रतिमोक्ष्यामि मालां कुब्जे हिरण्मयीम् अभिषेक्ते च भरते राघवे च वनं गते जात्येन च सुवर्णेन सुनिष्टप्तेन मन्थरे लब्जार्था च प्रतीता च लेपयिष्यामि ते स्तगो
मुखे चातिलकं चित्रं जातरूपमयं शुभं कारयिष्यामि ते कुब्जे शुभान्याभरणानि च परिधाया शुभे वस्त्रे देवदेवापचरिष्यसि चन्द्रमाह्वायमानेन मुखेन प्रतिमानन गमिष्यसि गतिं मुख्यां गर्हयन्ति द्विषज्जनं तवापि कुब्जाः कुब्जायाः सर्वाभरणभूषिताः पादोपरि चरिष्यन्ति यथैव त्वं सदा मम इति प्रशस्यमाना सा कैकेयीमिदमब्रवीत् शयानां शयने शुभ्रे वेद्यामग्निशिखामिव गतोदके सेतुबन्धो न कल्याणी विधीयते उत्तिष्ठ कुरु कल्याणी राजानामनुदर्शया तथा प्रोत्साहि देवी गत्वा मन्थरया सह क्रोधाकारं विशालाक्षी सौभाग्यमदगर्विता अनेकशतसहस्रं मुक्ताहारं वराङ्गना अवमुच्यावरार्हाणि शुभान्याभरणानि च ततो हेमोपमा तत्रा कुब्जावाक्यवशं गता सम्मिश्य भूमौ कैकेयी मन्थरामिदमब्रवीत् इह वामामृतां कुब्जे नृपाया वेदयिष्यसि वनं तु राघवे प्राप्ते भरतः प्राप्स्यति क्षितं न सुवर्णेन मे हृद्यो न रत्नेर्न च भोजनैः एष मे जीवितस्यान्तो रामो यद्यभिषिच्यते अथो पुनस्तां महिषीं महीक्षितो वचोभिरत्यर्थमहापराक्रमैः उवाच कुब्जा भरतस्य मातरं हितं वचो राममुपेत्य चाहितं प्रपत्स्यते राज्यमिदं हि राघवो यदि ध्रुवं त्वं स्वसुता च तप्स्यसे अथो हि कल्याणी तत्तथा यथा सुतस्ते भरतोऽभिषेक्ष्यते तथातिविद्या महिषी तु कुब्जया समाहता सभागिषुभिर्मुहुर्मुहुः निधाय हस्तौ हृदयेति विस्मिता शशंस कुब्जां कुपिता पुनः पुनः रामस्य वामां विषयं गतामितो निशम्य कुब्जे प्रतिवेदयिष्यसि वनं गते वा सुचिराय राघवे समृद्धकामो भरतो भविष्यति अहं हि नैवास्तरणानि न स्रजो न चन्दनं नाञ्जनपानभोजनं न किञ्चिदिच्छामि न चेह जीवितं न चेदितो गच्छति राघवो वनम् अथैतदुक्त्वा वचनं सुदारुणं निधाय सर्वाभरणानि भामिनी असंवृतामास्तरणेन मेदिनीं तथाधिशिष्ये पतितेव किन्नरी उदीर्णसंरम्भतमो वृतानना तथावमुक्तोत्तममाल्याभूषणा नरेन्द्रपत्नी विमना बभूव सा तमो वृता दौरिव मग्नतारा। तत्सदिति श्रीमद् रामायणे वाल्मीकि आदि कवये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे रामप्रवासनोपाय चिन्ता नाम 9मः सर्गः।